तुम्हारी एक प्रार्थना तुमसे मैया, కూడా ఎక్కడికి వెళ్ళి ఆగింది మనస్సు? సింహావలోకనం చేస్తే ప్రసాదం దగ్గరికి వెళ్ళి ఆగింది, తీర్థం దగ్గరికి వెళ్ళి ఆగింది. ఓహో, తత్కారణంగా పరమాత్మ అందరివాడు కదా, అసలు అలాంటి వాడి విషయంలో ఇలాంటి పొరపాటు చేశానేమిటి అని అనుకున్నాడు. కాస్త ఆలోచన చేశాడు, మళ్ళీ వెనక్కి తిరిగి వెళ్ళాడు. తీర్థం మూడేసి దోసెళ్ళు మురయూచు శిరమున, మూడేసి దోసెళ్ళు మురయూచు శిరమున, నేడు మన బాలలకు వేడుకగా పోదాము. మూడేసి దోసెళ్ళు మురయూచు శిరమున, నేడు మన పసి బాలలకు వేడుకగా పోదాము. శశిముఖులారే एवं भगस्य द्रव्यानि एतत् श्री गोदाकर्मण्य महोत्सवाराधनांग कर्मणेन संकल्पिता एतत् कन्यादान सात्गुण्यता सिद्ध्यर्थं सालग्राम गोपो हिरण्यदानानि च करिष्ये। कन्यादानं मोहं करिष्ये। संकट क्षण दूर करे, ओम जय जगदीश हरे। अस्मत्कुलेश्वरं देवम् अस्मत्शत्रुविनाशनम् अस्मदीष्टप्रदातारं शास्तारं प्रणमाम्यहम्। स्वामी शरणमय्यप्पा, स्वामी शरणमय्यप्पा। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। स्वाहा। ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। स्वाहा। ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि। नोभाभिभर्म्यहमिन्द्राग्ने अहमश्विनोभा अहं सोमाहनसं बिभर्म्यहं दष्टा आरमतपोषणं भगम् अहं दादामि द्रवीणं क्षम्यतां महेश्वरी। अपराध सहस्राणि क्रियन्ते अहर्निशं मयि। सीताराम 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 जय सीताराम। ऐसा ये बासाई दिगंबरा अक्षय रूपावतारा सर्वहि व्यापक तो श्रुति क्षमस्थैर्या सतीश नामधेयस्य सिन्धिया नामधेयवत्याः सह कुटुम्बानां क्षमस्थैर्या तिरुमानस्य वृक्षान्नाय वशान्नाय सोमवृष्टाय वेधसे तोमैर्विधेमः। तेरे बिन और न दूजा पास करूं जिसकी। ओम जय जगदीश हरे। तुम पूरन परमात्मा तुम अंतर्यामी। मंदरगिरि मोसिन कूर्मवतारुनि कृपमन कुंडग सुरल कोरकु। मंदरगिरि मोसिन कूर्मवतारुनि कृपदासविता भागम चित्रमेमहे। ओम गंधद्वारांधरादर्शान् नित्यपुष्टाङ्गरीषिणीं ईश्वरीं द्रवभूतानां तामिहापक्व
पक्वये श्रियं मृत्तिके हनमे भावं जन्म अखिल धृतौ व्रतः सचेति विषयं रम्यं वसुः पौरवनन्दनः इंद्रोपदेशाज्जग्राह रमणीयं महीपतिः अभाय नमः परम पवित्रమైన శ్రీ కామేశ్వరి దివ్య సంస్థానం జగన్మాత యొక్క దివ్య ఆశీస్సులతో క్షేత్ర అధిష్ఠితులైనటువంటి సమస్తమైనటువంటి దేవీ దేవతల యొక్క దివ్య అనుగ్రహంతో సంవత్సరాదిలో వసంత నవరాత్రి ఉత్సవ ఎంచుకొని సంపన్నంగా కళ్యాణ कृष्ण हरि जय जय राम कृष्ण हरि जय जय राम कृष्ण हरि. Vairagya is not against raga. Raga is against is dvesha, like dislike. Vairagya is going beyond likes and dislikes. So first Viveka, second Vairagya. Third is the spiritual wealth. Shamadhi Shatka Sampatti. So, Shama, Dhamma, Uparati, Shraddha, Titiksha, Samadhana, this sixfold spiritual wealth is necessary. Then only we can think of discussing and discovering our divinity. And the last is Mumukshutva. Mumukshutva means what? Is also very शुभां ददासि दारिद्र्य दुःख परिहारणिका त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि शंकराचार्य जयंती सायं प्रदोष समये आदि शंकराचार्याभिषेचनं करिष्ये ओम स्मृति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादशंकरं लोकशंकरं शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तो पुनः पुनः श्री जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमः श्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः वासवाम्बायै विद्महे कुसुमपुत्री च धीमहि तन्नो वासवी प्रचोदयात् स्वाहा ओम वासवाम्बायै विद्महे कुसुमपुत्री च धीमहि तन्नो वासवी प्रचोदयात् स्वाहा ओम वासवाम्बायै विद्महे कुसुमपुत्री च धीमहि तन्नो वासवी प्रचोदमे गृहात् गन्धद्वारां दुराधर्षान् नित्यपुष्टाङ्करीषिणीं ईश्वरीकुं सर्वभूतानां तामिह बह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनाको रोपमन्नस्य मयि श्रीष्टयतां यशः कर्तमेन प्रजा भूतस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे षञ्चतुष्पदे नमः भवस्ते सूत्रेण नमः जरवस्ते सूत्रेण नमः ईशानस्ते सूत्रेण नमः पशुधरस्ते सूत्रेण नमः रुद्रस्ते सूत्रेण नमः उग्रस्ते सूत्रेण नमः भेषस्ते सूत्रेण नमः महादेवस्य पत्रेण नमः श्रीदेव तीनों लोक हाकते कापे भूत पिशाच निकट नहीं आवे महावीर जब जय महादेरा कीजे नाशन जय महादेरा राम लक्ष्मण जानकी जय बोलो हनुमान की राम लक्ष्मण जानकी जय बोलो हनुमान की राम लक्ष्मण जानकी जय बोलो. And pray according to their hearts, pulsations and motivations. But the entire devotional worship constitutes a very important एतावानस्य महिमाथोऽध्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि नारायण नमस्तेस्तु नरकार्णवतारका पाद्यं गृहाण देवेश मम सौख्यं विवर्धय सांगत परिवार समेत नमामि. बोलिए सत्यनारायण भगवान की प्रियाय वहि देवाः आत्मन्नात्मन्नित्या मन्त्रयदा तस्मै षष्ठकं बोध प्रत्यशृणोत् षष्ठो
यजमानाः सर्वान् कामान् सर्वान् यजमानाः सर्वान् कामान् अश्विना कुमारस्साह देव्यः दीर्घायुरस्तु सोमाकः तं युवं देवावश्विना परमेश्वर भगवाने परमात्मा परब्रह्म च विराजं चाभिश्चैर्याजनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासकुं सृजामसि वीर्यङ्करवावहै क्षम्यतां महेश्वरी अपराध सहस्राणि क्रियन्ते अहर्निशं रम्यकपर्दिनि शैलसुते रञ्जनी रामामात्यस्वरशोधिनी वेङ्कटमहिमेलकर्तुरागचरी गोविन्दबोधिनि श्यामशास्त्री मानुष विग्रहाय नमः ओं श्रीवस्तुगोस्तुभधराय नमः ओं यशोदावत्सलाय नमः ओं हरये नमः ओं देवकीनन्दनाय नमः ओं श्रीजाय नमः ओं नन्दगोपप्रियात्मजाय नमः ओं यमुनाविग्रहणे नमः ओं बालाभद्रप्रियानुजाय नमः ओं बोधनाजीवनोहाराय नमः ओं जगदाधुरभञ्जनाय नमः ओं नन्दवचारनन्दने नमः ओं सच्चिदानन्दविग्रहाय नमः ओं नवनीतदीप्ताय नमः ओं नवनीतनराय नमः ओं नघाय नमः ओं नवनीतहरायणे नमः ओं मुजुकुन्दप्रसाराय नमः ओं षोडशस्त्रीसहस्रेशाय नमः ओं त्रिभङ्गिने नमः ओं मधुराकृतये नमः ओं शुचिकावाद्विदे नमः ओं गोविन्दाय नमः ओं योगिनाम्पतये नमः ओं मंत्रिणे नमः मंगलदायकाय नमः ब्रह्मदाय नमः प्राज्ञाय नमः प्रमोदाय नमः मोदकप्रियाय नमः धृतिमते नमः मतिमते नमः कामिने नमः कवित्थवनप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपाय नमः ब्रह्मविदे नमः ब्रह्मवन्दिताय नमः महादेवा जय गणेश देवा माता जाकी पार्वती पिता महादेव जय गणेश देवा माता जाकी पार्वती पिता महादेव जय गणेश बाबा का रात వెలిగించండి माता जाकी पार्वती पिता माता जाकी पार्वती पिता महादेव गणपति बप्पा जय गणेश देवा माता जाकी पार्वती पिता महादेवा भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं ओम सौम्याजै स्वाहा ओम ब्रह्मलोकनिवासिन्यै स्वाहा ओम प्रणव प्रतिष्ठा प्रणव प्रतिपाद्यार्धायै स्वाहा ओम प्रणतोर्धरक्षणायै स्वाहा ओम जलांजलि सुधा संतुष्टायै स्वाहा ओम जलगर्भायै स्वाहा ओम जलप्रियायै स्वाहा ओम स्वाहायै स्वाहा ओम स्वधायै स्वाहा ओम सुधा संस्थायै स्वाहा ओम स्रौषड्वषड्वषट्क्रियायै स्वाहा ओम सुरभ्यै स्वाहा ओम षोडशकलायै स्वाहा श्रीमात्रे नमः ओम ऐं श्रीमा स्वाहा यज्ञाय स्वाहा
ह्रीं श्रीं कल्याण्यै नमः ॐ ऐं ह्रीं श्रीं जगदेकन्दाय नमः ॐ ऐं ह्रीं श्रीं करुणारससागराय नमः ॐ ऐं ह्रीं श्रीं कलावत्यै नमः ॐ ऐं ह्रीं श्रीं कलालापाय नमः ॐ ऐं ह्रीं श्रीं कान्ताय नमः ॐ ऐं ह्रीं श्रीं कादम्बरीप्रियाय नमः ॐ श्रीं महासनाय नमः ॐ ऐं ह्रीं श्रीं महायागग्रमाराध्याय नमः ॐ ऐं ह्रीं श्रीं महाभैरव दानम ऐं श्री महेश्वर महाकल्प महातांडव साक्षिण्ये नमः ऐं श्री महाकामेश महेश्ये नमः ऐं ह्रीं श्रीं महात्रिपुरसुन्दर्यै नमः ऐं श्रीं चतुष्षष्टिपचाराढ्याय नमः ऐं महात्रिपुरसुन्दर्यै नमः ऐं श्रीं चतुष्षष्टिपचाराढ्याय नमः ऐं ह्रीं श्रीं चतुष्षष्टिकलामये नमः ऐं श्रीं महाचतुष्षष्टिकोटियोगिनी गणसेविताय नमः ऐं श्रीं मनोविद्याय नमः ऐं श्रीं चन्द्रविद्याय नमः ऐं श्रीं भावों माइन श्री मराले बंदगमनाय भावों माइन श्री महालावण्य सेवदेर भावों माइन श्री दरबारुणाय भावों माइन श्री नमोद्यांगे नमः ओम माइन श्री सर्वाभरण भूषिताय भावों माइन श्री कामें सुरंकस्ताय भावों माइन श्री शिवाय नमः श्रीं गांगलोलुपाय नमः ऐं श्रीं कल्पनारहिताय नमः ऐं श्रीं घास्थाय नमः ऐं ह्रीं श्रीं मक्कान्ताय नमः ऐं श्रीं कान्तार्थ विग्रहाय नमः ऐं श्रीं कार्यकारण निर्मुक्ताय नमः ऐं ह्रीं श्रीं कामकेल गौरी मनोनायकस्य श्री सांब सदाशिवस्य परिपूर्ण अनुग्रह सिद्ध्यर्थम मम जन्माभ्यासादि शांति शांति स्वस्ति दिव्य प्रबंधम अवधारय दुर्गाये दुर्गपारायै सारायै सर्वकारिण्यै तथैव कृष्ण शासुरमर्दिनि रम्यकपर्दिनि शैलसुते One mantra in 1,000 names of goddess. Trikonagayai namaha. Trikonagayai means triangle form. Bindu Trikona Vasukona Shatkona Vasukona. There is the Shri Yantra. हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते विजित सहस्रकरैक सहस्रकरैक सहस्र त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते तनुजनिरोषिणि दितिसुतरोषिणि विपुरोलासञ्जातवेदः प्रातस्सावेदिः यावसो रोला अग्नेपतितस्तुभ्यं बाघा परिष्कृतः तञ्जूषस्वयविष्ठ्या अग्नेभिः पुरोलासमाहुतन्तिरो अन्यं सहससो नरस्य ध्वरे हितः
यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदाराम् तां पद्मिनीं हि प्रस्तुत्याय नमः ओं अघोररूपाय नमः ओं व्यालव्याय नमः ओं वासुकये नमः ओं वरप्रदायकाय नमः ओं वनचराय नमः ओं वंशवर्धनाय नमः ओं वासुदेवशयनाय नमः ओं वटवृक्षार्चिताय नमः ओं वृष विप्रवेशधारिणे नमः तस्वाय च वामनाय च नमो गते च वदितीयते च नमो भाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः नः प्रचोदयात् सृष्टो या सर्गरूपा जगदवनविधौ पालिनीया च रौद्री संहारे चापि यस्या आद्याय च वैजन्ताय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्याय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमो वाद्याय रेष्म्याय च नमः नमो वास्तव्याय च वास्तुपाय च वास्तुपायेति नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः वो नमः गणपतिं साङ्गं सायुधं सवाहनं शक्तिपत्नी मित्रोवार्तमेतो अस्मिन् हरिद्राबिम्बे सम्मुखं महागणपतिमावाहयामि स्थापयामि पूजयामि ऑफर इन फ्रंट ऑफ गणेश असुनीते प्रणस्माचक्ष पुनः प्राणमेहनोदय भोगं जोक्पस्यं सूर्यमुच्चरं तवनोदयमया आनस्वस्ति अमृतं वै प्राणामृतमापः प्राणानेवेथा स्थानपक्वेते स्वामिन् सर्वजगन्नाथ यावत् भयेषु च नामानि एतानि संकीर्त्य फलम् ईप्सितम् आदित्यापरिस्पृशं मोग्रं चेत्तारपति राजमग्रन्य अर्वाञ्चमिन्द्रममुतो हवामहे योगोजिद्धनजिदश्वजिद्यः इमन्नो यज्ञम्य गवेचिरस्वास्य गुर्मो हरिवो मेदिनन्त्वा तुम हो एक अगोचर सबके संन्यास योगो नाम अष्टादशोऽध्यायः मां परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः।